म्राज्यमतिथिं जनानामासन्नापात्रञ्जरयन्त देवाः शिखायैव षट् ॐ मर्माणि देवर्मणा चादया हि सोम स्त्वा राजामृतेनानुवसाम्मा उरोर्वरीयो वरुणस्ते कृणो दुजयन्तन्त्वानुदेवा मदन्तु कवचाय ॐ ॐ विश्वतस्य श्रुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वत सुपात सम्बाहुयां धमति सम्पद त्र्यैध्याव भूमि जनयन् देव एका नेत्रत्रयाय वौषट् ॐ मानस्तोकेतनये मान आयुखि मानो गोकुमानोऽस्वे खुरीरिखा मानो वीरा न्तः तदमिद वा महे अस्त्राय फलम् ध्याये नित्यं महेशं रजत गिरिनिभां चारु चन्द्रावतंस रत्ना कल्पोज्ज्वलागम् परस् मृगवरा भेतिहस्तं प्रसन्नं पद्मासेन वसाना विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं नमः पार्वतीपतये हर हर महाहे हरिः ॐ मा गणान्त्वा गणपति गुं भवामहे प्रियानां त्वा प्रियापथि गुं भवामहे निधिनां त्वा निधिपथि गुं भवामहे

आवृतः स प्रमारिहयः सप्तदैव्याः पूर्वेकाम् कां धीरा अन्वाले भीरे रथियो न रश्मिना जाग्रत दूर मुदयति दैवंत दू सुप्त तथवैति दूरंग मंज्योति खाज्योतिरे कन्वे मन शिव संकल्पमस्तु जे न कर्माण्य पशो मणिखिणु जे कृणवंति विदधे बुधीरा पूर्वम् ज प्रजाना